क्षोधारा गणेशूर्यादिमात्रः आवनम् आसनम् पादनम् स्तोर्यम् त्याज्मनान्ते गंधम समर्पयामि। ऊपर माताजी ने जरा कंकुना छाटा नाखो। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। माताजी ने फूल बताव्યું गंधपुष्पैः संपूज्य जरा घटना दाણા લઈને જલી રાખું। यक्षदा परमा दिव्या सर्वकाम फलधारा समन्वित शकटेश्वर्यादिमन्त्रः परमाचार्य ने घटना दाણા ચડાવ્યું। સાદું ફૂલ ને પાણી પેલી બાજુ જો ને છે બાજુ હા કંકુ ને ભાતના દાણા વધાવીને પછી માતા